ओम ओम नमो भगवते रुद्राय। ओम नमस्ते रुद्रमन्यवतोपेशवे नमः। नमस्ते अस्तु धर्मणे बाहुभ्यां ते नमः। या तेषु शिवतमा शिवं बभूव ते धनुः। शिवा शरव्या या कवतया नो रुद्रमण्या। या ते रुद्रशिवा तनूरघोरा पापकाशिनी। तया नस्तनुभाषन्तमया गिरिशन्ताभिजाकशीः। या विशुं गिरिशन्तः से विपर्षस्तवे। शिवां गिरित्रतां कुरु माहि पुंसि पुरुषं जगत्। शिवे नमसा त्वा गिरिशाक्षा वदामसि। यथा न सर्वमिज्जगत् यक्ष्मगुं सुमना असर। अद्य वो जगद्विभक्ता प्रथमो दैव्योऽभिषक्। कलियुगस्य सर्वान्तं भयं सर्वाश्रयातु धान्यः। असौ यस्ताम्रो अरुणोत्तमभृस्तु मङ्गलः। ये चेमागुं रुद्राभितो दिक्षु शिता सहस्रशो वैशागुं नेडयीमहे। असौ यो वसर्पतिरीलग्रीवो विलोहितः। उदैनं गोपादृशन्नदृशन्नुदहार्यः। उदैनं विश्वाभूतानि सदृष्टो मृडयातिनः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय पीठुषे। अथो ये अस्ति सत्त्वानोऽहं तेभ्यो नमः। प्रमुच धर्मस्य उभयोरात्मयोर्जां। याश्च ते हस्तैषवः पराता भगवो वप। अवतत्यथं स्वगुं सहस्राक्षशतेषु निशीर्षण्यानां मुखा शिवो न सुमना भव। विजृन्धनुः कपर्दिनो विशल्यो बाणवागुं उत। अनेसन्नस्येष आभुरस्य निषङ्गतिः। या ते हेतिर्मीडुष्टमहस्ते बभूव ते धनुः। अयास्मान् विश्वतस्मयक्ष्मया परिभुजा। नमस्ते अस्वायुधाय नातताय दृष्टवे। भुगाभ्यामुदुते नमो बाहुभ्यां तव तन्मने। परिते धन्मनो हेतिरस्मान् वृणक्तु विश्वतः। अधो यशसु स्थितवारे अस्मन्निदेहितम्। नमो हिरण्यवाहवे सेनान्ये दिशांश पतये नमो। नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः। कस्मिन्नराय द्विषीमते पतीनां पतये नमो। नमो भवदुषाय विव्याधिनेनानां पतये नमो। नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो। नमो भवस्य हेत्ये जगतां पतये नमो। नमो रुद्राय तथाविने क्षेत्राणां पतये नमो। नमः सूताय हन्त्याय वनानां पतये नमो। नमो रोहिताय स्थपतये वृक्षाणां पतये नमो। नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो। नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो। नमः उच्चैघोषाय कन्द्रेते पत्तीनां पतये नमो। नमः कृतिसहिताय धावते सत्त्वनां पतये नमः। नमः सहमानाय निर्व्याधिन आव्याधिनीनां पतये नमो। नमः ककुवाय निषङ्गिणे सेनानां पतये नमो। नमो निषङ्गिणे शुचिमते तस्कराणां पतये नमो। नमो वञ्चते परिवञ्चते सायूनां पतये नमो। नमो निचेरवे परिचरायारण्यानां पतये नमो। नमस्कृताविभ्यो जिगागुं सद्भ्यो मुष्णतां पतये नमो। नमोऽसि मद्यो नक्तं चरद्य प्रकृतानां पतये नमो। नमः उष्णीषिणे गिरिचराय कुलञ्चानां पतये नमो। नमः इषुमध्यो धन्वानिभ्यश्च वो नमो। नमः आतन्वानेभ्यः प्रतिदानेभ्यश्च वो नमो। नमः आयच्छद्यो विचरभ्यश्च वो नमो। नमो सद्यो विद्यभ्यश्च वो नमो। नमः आसीनेभ्यश्च शयानेभ्यश्च वो नमो। नमः स्वपद्यो जाग्रद्भ्यश्च वो नमो। नमः तिष्ठद्यो धावद्भ्यश्च वो नमो। नमः सभाभ्यः सभापतिभ्यश्च वो नमो। नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः। नमः व्याधिनीभ्यो विविध्यन्तीभ्यश्च वो नमो। नमः उग्राभ्यश्च उग्रतीभ्यश्च वो नमो। नमो वृत्सेभ्यो वृत्सपतिभ्यश्च वो नमो। नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो। नमो गणेभ्यो गणपतिभ्यश्च वो नमो। नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो। नमो महद्भ्यः शुल्कगणेभ्यश्च वो नमो। नमो रथिभ्यो रथेभ्यश्च वो नमो। नमो रथेभ्यो रथपतिभ्यश्च वो नमो। नमः सेनाभ्यः सेनानिभ्यश्च वो नमो। नमः
शत्रुभ्यः संगृहीतृभ्यश्च वो नमो नमः शत्रुभ्यो रथकालेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः शिशुकृभ्यो धन्वकृभ्यश्च वो नमो नमः मृगयुभ्यश्च वो नमो नमः श्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रुतिकण्ठाय च नमः कपटदिने च प्रयुक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मीडुष्टमाय च इषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आशवे चाजिराय च नमः शीघ्रियाय च शीघ्राय च नमः ऊर्ण्याय च वत्सन्याय च नमः श्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपगल्भाय च नमो जगन्याय च बुद्ध्याय च नमः सोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च कल्याय च नमः श्लोक्याय च अवसान्याय च नमो वन्द्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च आशुरथाय च नमः शूराय च अवबिन्दते च नमो वर्णे च वरुधिने च नमो विल्मिने च कवचिने च नमः श्रुताय च सुसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो कृष्णवे च प्रभुषाय च नमो दूताय च प्रहृताय च नमो शङ्गिने च श्रीमते च नमः तीक्ष्णे च वेचायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैश्रन्ताय च नमः कूप्याय च वट्याय च नमो वर्ष्याय च वर्षाय च नमो नेद्याय च विद्युत्याय च नमः ईद्रियाय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शन्वाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थाय च कूल्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय चोतरणाय च नमः आतार्याय च लाध्याय च नमः शक्याय च फेन्याय च नमः सिकत्याय च प्रभार्याय च नमः हिरण्याय च प्रपत्याय च नमः किगुंशिलाय च क्षयणाय च नमः कपर्दिने च पुनस्तये च नमो गोष्ठ्याय च गह्याय च नमः स्तल्प्याय च गेयाय च नमः काट्याय च गर्वहेष्ठाय च नमो हृदयाय च निवेष्ट्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्याय च हरित्याय च नमो लोप्याय चोदप्याय च नमः ऊर्व्याय च सूर्याय च नमः पर्ण्याय च पर्णशद्याय च नमो अग्रमाणाय च विघ्नते च नमः आकिरते च प्रकिरते च नमो वकिरिकेभ्यो देवानागुमहृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वल्केभ्यो नमः आविर्वदेभ्यो नमः आमीवकेभ्यः द्रापे अन्धसस्पते दरिद्रनीललोहिता येषां पुरुषाणाम् येषां पशूनाम् आभिर्मारोमो येषां किञ्चनाममत् या ते रुद्रशिवा तनु शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया नो मृगजीवसे इमागुं रुद्राय तवसे कपर्दिने शयद्वीराय प्रपदामहे मतिम् यथा नश्यमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मन्ननातुरम् मृडानो रुद्रोदनो मयस्कृति शयद्वीराय नमसा विधेमते यच्छञ्चयोश्रमधुराय चेपिता तदश्याम तव रुद्रप्रणीतौ मानो महान्तमुतमानो अर्भकं मानमुक्षन्तमुतमानमुक्षितम् मानो वदी पितरं मोत मातरं प्रियामानस्त्वनुवो
दिशः मानस्तोके तनये मान आयुषिमानो गोषुमानो अश्वेषु रीरिषः वीरान् मानो रुद्रभावितो मधीर्हविष्मन्तो नमसा विधेमते आरात्ते गोघ्न उत पूरुषघ्ने वीराय सुम्नमस्मेते अस्तु रक्षा च नो अरिजदेव ब्रूयता च नः शर्म यच्छद्विबर्हाः स्तुतिश्रुतं गन्तसरं युवानं मृगनमुपहत्नुमुग्रं मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवपन्तु सेनाः परिणो रुद्रस्य हेतिर्वृणत्तु परित्वेषस्य दुर्मतिरघायोः अवस्थिरा भगवद्भ्यस्तनुष्वमीधुरस्तोकाय तनयाय मृय मीदृष्टमशिवतम शिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृतिं वसान आचर पिनाकं विप्रदाभिः विकृतविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोऽन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रदा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृति सहस्राणि सहस्रशो ये रुद्रादिभूम्या तेषागुं सहस्रयोजने वदन्वानि तन्मसि अस्मिन् महत्यर्नवे अन्तरिक्षे भवादि नीलग्रीवाश्रिकण्ठाः शर्वादः क्षमाचराः नीलग्रीवाश्रिकण्ठादिवगुं रुद्रा उपश्रिताः ये वृक्षेषु सस्मिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखा सप्तपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पथान् पतिरक्षय ऐलभृदायुधः ये पीठानि प्रचलन्ति श्रीमावन्तो निषङ्गिणः ययेतावन्तस्य भूयागुंसस्य दिशो रुद्राभितस्थिते तेषागुं सहस्रयोजने वदन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिवि येषामन्नं वातो वर्षुविश्वस्तेभ्यो दश दक्षिणा दश दशोर्ध्वास्तेभ्यो नमस्ते नो मृणयन्तु ते यः विश्वो यच्छितो दिशितं भोजं वेददामि ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनां मृत्योर्मुक्षीयमामृतात् ज्येष्ठं च माधिपत्यं च मे मन्युश्च मे भावश्च मे वश्च मे मभश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे प्रश्मा च मे द्राहुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे विशिष्ट मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमानं च मे सूतं च मे सुकृतं च मे रिक्तं च मे वेद्यं च मे भूतं च मे भविष्यं च मे सुखं च मे सुपथं च मरुद्धं च मरुद्धिश्च मे कृतं च मे कृतिश्च मे मतिश्च मे सुमतिश्च मे शं च मे मयश्च मे ॐ शान्ति शान्ति शान्तिः। Can we have this Vaishnavi and Adarsh forward? So please provide them the stand-up please. Stand please with it. लं पृथिवी तत्पात्मने श्रीरुद्रदेवताभ्यो नमः। गन्धं परिकल्पयामि।
Gandham Parikalpayami. Please take sprinkle and then drop on them. Thank you. The next one is flowers. Flowers, this flower. And flower, 1 or 2 flowers, please. Okay. No, this flower. Take one flower and then offer, please, both of you. Hum Akasatattvatmane Sri Rudradevatabhyo Namaha Pushpani Parikalpayami. Next one is incense. The next one is Bind. Yam Vayutattvatmane Sri Rudradevatabhyo Namaha Dhupam Parikalpayami. Next one is Deepa. Apaya. Ram Agnitatvatmane Sri Rudradevatabhyo Namaha Deepam Parikalpayami. This is rice water and Amrita. The knowledge is Vam Amritattvatmane Sri Rudradevatabhyo Namaha. Please place it there. Then we do both. Naivedyam Parikalpayami. Om. Put the mala also. Spirit on the Lord. Om Bhurvasvah Om Tatsaviturvarenyam Bhargo Devasya Dhimahi Dhiyo Yo Nah Prachodayat Kritam Tva Satyena Parishanchayami Nutmastu Anutopastarmadi Swaha. Om Naivedyam Phalani Nivedayami. Om Pranaya Swaha. Om Apanaya Swaha. Om Dhyanaya Swaha. Om Udanaya Swaha. Om Samanaya Swaha. Chemadje Paniyam Samarpayami. Hastau Prakshalayami. Padau Prakshalayami. Mukhe Siddharthamniyam Samarpayami. Uttarapasnam Samarpayami. Now this offering of prayers, like you have offered all the limits. Sam Sarvatattvatmane Sri Rudradevatabhyo Namaha Sarvopachara Pujam Samarpayami.